श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 43 त्रिचत्वारिंशः सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया चैत्य प्रासादो न विनाशितः तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलं चैत्यप्रासादमाप्लुप्त्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनुमान् मारुतात्मजः आरुह्य गिरिसङ्काशं प्रासादं हरियूदपः बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः सम्प्रदृश्यतु दुर्दर्शं चैत्यप्रासादमुत्तमं हनुमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत् स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता श्रोत्रगादिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः अस्त्रविज्जयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्तो गमिष्यामि मिषतां सर्वरक्षसाम् एवमुक्त्वा विमानस्थः चैत्यस्तान् हरियूदपः ननादभीमनिर्ह्रातो रक्षसां जनयन् भयम् तेन शब्देन महता चैत्यबालाशतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वदान् विसृजन्तो महाकाया मारुतिं पर्यवारयन् ते गदाभिर्विचित्राभिर्परिगैर्काञ्चनाङ्गतैः अजग्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः आवर्त इव गङ्गायाः तोयस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसां गणः ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः प्रासादस्य महान्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः ततस्तं भ्रामयामास शतधारं महाबलः तत्र चाग्निर्समभवत् प्रासादश्चाप्यदह्यत दह्यमानं ततो दृष्ट्वा प्रासादं हरियूदपः स राक्षसशतं हत्वा वज्रेणेन्द्र इवासुरान् अन्तरिक्षे स्थितः श्रीमान् इतं वचनमब्रवीत् मादृशानां सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम् अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः दशनागबलाः केचित् दशगुणोत्तराः केचिन्नाह सहस्रस्य बभूवुस्तुल्यविक्रमाः सन्ति चौगबलाः केचित् वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रासन् हरियूदपाः ईदृक्विदैस्तु हरिभिः वृतो दन्दनहायुधैः शतैः शतसहस्रैश्च
कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरी लङ्का न यूयं न च रावणः यस्माद्दिक्ष्वाकुना तेन बद्धं वैरं महात्मना। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 43 सर्गः। सर्गं 44 चतुश्चत्वारिंशः सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामदनुर्धरः रक्तमाल्याम्बरधरः स्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनः चण्डः समरदूर्जयः धनुःशक्रधनुः प्रख्यं महद्रुचिरसायकं विस्फारयानो वेकेन वज्राशनिसमस्वनं तस्य विस्फारकोशेन धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रतेन करयुक्तेन तमागतम् उदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोरणविडङ्कस्तं हनुमन्तं महाकपिं जम्बुमाली महाबाहुः विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरं तस्य तच्छुशुभे ताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः ककोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य सिक्षेप बलवद्बली तां शरैर्दशभिर्क्रुद्धः ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमान् चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिर्चिच्छेद वानरं पञ्चभिर्भुजे शिरस्येकेन बाणेन दशभिस्तु स्तनान्तरे शशरैः पूरितधनुः क्रोधेन महतावृतः तमेव परिकं गृह्य भ्रामयामास वेगतः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिगं पादयामास जम्बुमालोर्महोरसी तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्नरतो नाश्वाः तत्रादृश्यन्त नेशवः सह तस्तरसा तेन जम्बुमाली महाबलः पपात निहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिं च निहतं किङ्करांश्च महाबलान् चुक्रोध रावणः श्रुत्वा कोपसंरक्तलोचनः। लास्ट् श्लोक मोक्षाब्धिरागम्। सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समाधिदेशाशु निशाचरेश्वरः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे
चतुश्चत्वारिंशः सर्गः। सर्गं 45। पञ्चचत्वारिंशः सर्गः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुः भवनात् तस्मात् सप्तसप्ताचिवर्चसः महाबलपरिवारा धनुष्मन्तो महाबलाः कृत्तास्त्रास्त्रविदां श्रेष्ठा परस्परजयैषिणः हेमजालपरिक्षिप्तैः ध्वजद्भिर्पताकिभिः तोयदस्वननिर्घोषैः वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टाः दडित्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्कर्षात् तप्तकाञ्चनभूषणाः अबिभेतुर्हनुमन्तं तोरणस्थमवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्बोधा विचेरुर्नैऋताम्बुदाः अवकीर्णस्ततस्ताभिः हनुमान् शरवृष्टिभिः अभवत् संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोगयामास तेषाम् आशुचरकपिः रथवेगं च वीराणां विचरन् विमलेम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मोगैर्मारुतः प्रभुरम्बरे सकृत्वा निनतं घोरं त्रासयंस्तान्महाचमुं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाप्यहनत्कांश्चित् पादैर्कांश्चित् परन्दपः मुष्टिनाभ्यहनत्कांश्चित् नगैर्कांश्चित् व्यधारयत् प्रममादोरसाकांश्चित् ऊरुभ्याम् अपरान् कपिः केचित् तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दशभयार्तितं विनेदुर्विस्वरं नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैः भूष्यकीर्णाभवत्रतैः स्रवतारुधिरेनाद स्रवन्त्यो दर्शितापती विविधैश्च स्वरैर्लङ्का ननादविकृतं तथा। लास्ट श्लोक मोक्षाब्धिरागं। सतान् प्रवृत्तान् विनिहत्य राक्षसान् महाबलश्चण्ड पराक्रमकपिः युयुत्सुरन्यैः पुनरेव राक्षसैः तमेव वीरोऽभि जगामतोरणम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 45 सर्गः।